विद्यम् आचार्यपूर्वरूपम् अन्ते भास्युत्तररूपम् विद्यासन्ति प्रवचनगुं सन्तानम् एत्यदि विद्यम् अथाधिध्वजम् आचापूर्वरूपम् विदोत्तररूपम् प्रजासन्ति प्रजननगुं सन्तानम् एत्यदि प्रजम् अताध्यात्मम् अतराहणपूर्वरूपम् उत्तराहणोत्तररूपम् वात्सन्देः जित्वा सन्तानम् नित्यध्यात्मम् इति मामकाशगुंहितान्द्रो भेदया शृणोतु अमृतस्य ते पदारणो भूयासम् शरीरं मे विचर्षणं कृत्वा मे मधुमत्सवा अन्नाद्यां पूरिविश्वं ब्रह्मणत्वोऽसि मे दया स्विदं मे गोपाय आवतिविदन्धाना उत्थानाचीरमात्मनः वासागुं सिमभगावच्च नमाने च सर्वदा तदोऽभ्येष्यमावः सोमसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः सुजने साधि स्वाहा तेषान्वस्य सोसाधि स्वाहा समापदप्रविशाधि स्वाहा समापदप्रविश स्वाहा तस्मिन् सहस्रशाखे विभागं द्वैवृते स्वाहा प्रपथायन्ति यच्छमासाहचनम् एवं मां ब्रह्मचारिणः स्वाहा निर्विवेको प्रमावस्यस्व भूर्भुवस्सु भरिति पायेता यश्रोऽध्यात्रयः तां चतुर्थे माताजमस्य प्रवेदयति महदिति ब्रह्मा तस्मात्मा देवता भूरिति वा अयं लोकः उपयित्यन्तरिक्षं सुभदित्यसौ लोकः महदित्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते इमाकग्निः उपयिति वायुः सुभदित्यादित्यः महदिति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुं शिवदीयन्ते भूरिति वा अर्चः उपयिति वायुगुं सुभदित्यादित्यः आदित्येन वाव सर्वे भेदामहीयन्ते भूरिति वै प्राणः उभयित्यपानः सुभरितो प्राणः महयित्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते चतस्रो व्याहृदयः आयो वेद स वेद ब्रह्म सर्वे एस्मै देवा बलिवा वदन्ति तयेषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोवयः अमृतो हिरण्मयः अन्तरेण तालुके येषस्तनहिवावलम्बते शान्तो विवर्तते योग्यशीर्षकपाले प्रतिष्ठति उपयिति वायो सुभदित्यादित्ये महयति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति वडसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मननानन्दं शान्तिसमृद्धममृतम्
इति प्राचीनयोग्यो वा आस्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आभवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अराध्यात्मम् प्राणो ज्ञानो बाणमुदानः समानः चक्षुश्रोत्रं मनो वाक् त्वच्चर्ममहगुं सर्गस्नावास्तिमध्या एतदधिविदाजऋषिरवोचते पान्तं वाधिदगुं सर्वम् पान्तेनैव पान्तग्रस्पृणोतीति ओ विधि ब्रह्मा ओ विधीदगुं सर्वम् ओमित्येतदनुहृदयः भव अभ्यो श्रावयेद्याश्रावयन्ति ओमिति सामानि गायन्ति ओगं सोविधि सहस्राणि सगुंसन्ति ओमित्यद्यप्रतिघनं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति मृदं च स्वाध्यायप्रवचने च सत्यं च स्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च नमश्च स्वाध्यायप्रवचने च नमश्च स्वाध्यायप्रवचने च अग्नयश्च स्वाध्यायप्रवचने च अग्निहोत्रं च स्वाध्यायप्रवचने च अधिदयश्च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च वृजनश्च स्वाध्यायप्रवचने च प्रजादिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपोनित्यपौरुसृष्टिः स्वाध्यायप्रवचने देवेन्द्रिनाको बहुप्रियः प्रस्थितवः अहं दृष्टस्य देव ये चित्तं गिरेरिव पूर्वपवित्रो वाजिरेवस्वमृतवस्मि पुरविदपुं सवच्चहं सुमेधामृतोक्षितः यदेथानुवचनं वेदमनोचाचार्यो वन्देवासिनमनुसाप्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रवदः आचार्याय प्रियन्तरमावृत्य प्रजातन्तुं आम्यवश्येत्सीः सत्यान्नप्रवदितव्यं धर्मान्नप्रवदितव्यं कुशलान्नप्रवदितव्यं बोध्येन प्रवदितव्यं स्वाध्यायप्रवचनाभ्यान्नप्रवदितव्यं देवपितृकार्याभ्यान्नप्रवदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यानि जनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एके चास्मश्रेयागुंसो ब्राह्मणाः तेषां प्रयाधनेन प्रश्वसितव्यं श्रद्धया ध्येयम् अश्रद्धया ध्येयं श्रिया ध्येयं क्रिया ध्येयं विया ध्येयं संविधा ध्येयम् अनयति ते गर्भविचिकित्सा वा वृद्धविचिकित्सा भास्यात् एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अणुक्षा धर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेताः अताभ्याख्यातेषु एतत्र ब्राह्मणाः संवर्षिणः युक्ता आयुक्ताः अणोक्षा धर्मकामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम्
एवमुपासितव्यम् एवमुचैतदुभास्यम् तन्नो मित्रः संवरुणः तन्नो भवत्वद्यवा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं बुधवादिशं सत्यभवादिशं तन्मामाभीत् तद्भक्तारमाभीत् आभीद्वाम् आभीद्भक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सगवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्ति शान्ति शान्तिः हिरण्यवर्णां वरणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयं लक्ष्मीं ध्यातवेदो भवावः तां महामहजातवेदो लक्ष्मीमणपगामिनीं यस्यां हिरण्यं विन्देयं गावस्वं पुरुषाढकम् अश्वपूर्वां नरमध्यां मतिराधप्रबोधिनीं श्रियं देवी भवद्वये श्रीर्मा देवी जुषता तां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृष्टां दर्पयन्तीं मध्ये स्थितां पद्मवह्नां चारुगोपक्वये श्रियं मणधक्काववां प्रभासां ज्वलन्तीं प्रियं लोके देवजुष्टामुदारां तां पद्मिनीं चरणमहं प्रपत्ति अलक्ष्मीर्मे नश्यतां स्वां वृणे आदित्यवर्णे तपसोदिधातो वनस्पतिर्तपवृक्षोत बिल्वः तस्य फलाडितपसाडुदन्तु मायान्तरायाच्च वाक्या अलक्ष्मीः उपैतुवां देवसकर्केत्तिश्च वनिरासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुद्धिपासावलां ज्येष्ठावलक्ष्मीर्नाथयाम्यहम् अभूतिमतवृद्धिं च सर्वान् निन्दत मे गृहात् गन्धद्वारां दुरादृशां नित्यपुट्टां करीषिणीम् ईश्वरीं सर्वभूतानां ताभिहोपद्वये श्रियं मनसक्का भवाकूतिं वाचः सत्यवतीपगी पशूनां रूपमण्डस्य मयि श्रीशयतां शः प्रथमेन प्रजाभूता मयि सम्भवगर्तवा इयं वासय मे कुले मातरं पद्मवाणिः आपत्पजन्तु स्निग्धानि चित्रीतवचने गृहे जते अपे मातरं इयं वासय मे कुले आद्रां करणीं गणां पद्मवाणिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेदो भवामः आद्राभ्यकरणीं यत्तिं सुवर्णां एव वाणिनीं पूज्यां हिरण्मयीं लक्ष्मीं ध्यातवेदो भवामः महापरजातवेदो लक्ष्मीमणपगामिनीं तस्यां हिरण्यं प्रबोधं गावो दास्यो स्वा अन्विद्येयं पुरुषाढकं पद्मप्रिये वद्विधिपत्तमुखे वत्पालये वत्पदलाय दाक्षी स्वप्रिये विष्णुमनोनुकूले स्वत्पादवत्पुमैतन्निदत्वा विहैजातस्य आनित्याजत्रियं वयोजविदभ्यो ददातु इयं पदानामुद्धवायं भजन्ति सत्यः सविता विदत्योरे ये वैनं तस्यावा ददाति तन्ततपजापटकृत्यं सन्दत्तं सन्दीयते प्रजया भूमिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो नीला प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो नीला प्रचोदयात् विजयी भव विजयी भव विजयी भव देव देव देवोत्तम देव गंभीर देवता सार्वभौमा श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायक जय विजयी भव व्याख्यामुद्राङ्गरसरसि जयी पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः
अम्लाश्री अमृतविषधै अंशुदिप्लावयं मामाविर्भूयात् कनकमहिमा मानसे वागधीशः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे प्रपद्येतं गिरिं प्रायः श्रीनिवासानुकम्पया इक्षुसारश्रवन्त्येव यन्मूर्त्या शक्कराहितम् श्रियत्कान्ताय कल्याणिधये निधयेत्तिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् जय विधै भव कवितार्किकसिंह सर्वतन्त्र स्वतन्त्र शीर्षा पुरुषा सहस्राक्ष सहस्रपाद सभूमिं विश्वतो धृत्वा अत्यजष्टस्यसाङ्कुलम् पुरुषयेवेदकं सर्वं तद्बोधं यच्च भव्यम् उदावृतस्तस्येषाः यदन्नेनातिरोहति चेतावानस्य महिमा ततोऽध्यायादस्य पुरुषः पादोकोऽस्य विश्वाभूतानि कृपादस्यामृतं दिति कृपादोद्भवदयित्पुरुषः पादोकोऽस्येतावपातुनः ततो विक्षुम्यक्रावत् साधनाण्डने हति तस्मात् विराडजायत विराजो अधिपूरुषः तज्जातोऽत्यधिष्यत पश्चाद्भूमिपतो पुरः देवायज्ञमकन्वता वसन्तो अस्यासीताज्यं ग्रीष्मयुग्मः शरद्धभिः सप्तास्यासन्वृद्धयः सप्तसमितकृताः देवायज्ञं गन्वानाः अवत्नन् पुरुषं पदं तं यज्ञं परिविप्रोक्षपुरुषं जातभक्तः येन देवायज्ञार्थयत्रे तस्मात् यज्ञात् सर्वभक्तः अमृतं शतास्यं मनोवृत्तागच्छत्येवायोग्यान् आरण्यान् ग्राम्याचे तस्मात् यज्ञात् सर्वभक्तः तजन्तावाणियज्ञे कल्पयन् मुखं किमस्य गो बाहूरूपाधामुच्यते ब्राह्मणो सुखमासीत् बाहूरान्यग्रः पूर्वदस्तयद्भैष्यः अभ्यागुं शूद्रो अजायत श्रवामणो जातः सूर्यो अजायत मुखादिं गच्छादिं च प्राणान् भागिरजायत नारायणाय सत्यं यो रावणीमहे आगुं यज्ञाय घातुं यज्ञपदये दैवे स्वस्ति न सुनः स्वस्तिर्वानुषेभ्यः ऊर्ध्वं जिगातु पेटजं तन्नस्तद्विपते सञ्चतुष्पते ॐ शान्ति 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 श्री भगवत रामानुज सिद्धांत
श्री लक्ष्मी नृसिंह षडगोपयतीन्द्र महादेव பெருமாள் தானே தெரியணும். நிறைய இருக்கு. श्री भगवद्राज सिद्धांत विद्यारण सार्वभौम श्रीमं षडगोप श्री वेदांत देशिक यतीन्द्र महादेशिकं परो स्वामी परों मृणपाल श्रीमद्वेदमार्ग प्रतिष्ठ भौम श्री लक्ष्मी नृसिंह दिव्य पादुका सेवक श्रीमं षडगोप श्री नारायण यतीन्द्र महादेशिकं परो स्वामी परो अमृतपाल श्रीमद्वेदमार्ग प्रतिष्ठापनाचार्य परमहंस वृषाचार्य सर्वतंत्र स्वतंत्र भयवेदांताचार्य श्री भगवद्राज सिद्धांत निर्धारण सार्वभौम श्रीवं षडगोप श्री रंगनाथ यतीन्द्र महादेशिकं அடைந்த குணங்கும் விளையாடு படுதியும் கொண்டு உன்னை உன்னை நேற்று கிடக்க நாட்டேன் என்னை ஒளிப்பட